ஸ்ரீஹரையே நம ஸ்ரீஹரையே நமஹரையே நம சர்க்கம் ஐம்பத்தி நான்கு ஸ்லோகங்கள் இருபத்தி ஆறு முதல் ஐம்பத்தி இரண்டு வரை நோ நமேஷோ கபிபேணி ग्रन्थन्त्यः सहसा पेतुर्स्तनन्दयदरास्त्रियः काश्चिदग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामिन्य इवाम्बरात् वज्रविद्रुमवैडूर्यमुक्ता रजतसंहितान् विचित्रान् भवनाद्धातून् स्यन्धमानाद्दर्शसः नाग्निस्तृप्यति काष्ठानां तृणानां च यता तथा हनुमान् राक्षसेन्द्राणाम् वदे किञ्चिन्न तृप्यते नाग्नेर्नापि विशस्थानां राक्षसानां वसुन्दरा न हनोमद् विशस्तानां राक्षसानां वसुन्दरा क्वचित् किं शुकसङ्काशाः क्वचिच्छाल्मलिसन्निभाः क्वचित् क्वचित कुङ्कुमसङ्काशाः शिखावह्नेश्चकशिरे हनोमता वेगवता वानरे न महात्मना लङ्कापुरं वृदग्धं तद् रुद्रेण त्रिपुरं यथा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयं प्रदीप्तो हनूमता वेगवता विसृष्टगा वे युगान्धकालानलतुल्यवेखक समारतोग्निर्ववृदे दिविस्पृक् विदूमरश्मिर्भवनेषु सक्त रक्षः शरीराज्य समर्पितार्चिः आदित्यकोटिसदृशः सुतेजा लङ्कां समस्तं परिवार्य तिष्ठन् शब्दैरनेकैर् अशनिभ्ररूढैः बिन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरदिप्रवृद्ध रोक्षप्रभ किं शुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकाशीरे भ्राग वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो नीलो वा रुद्रोऽग्निरर्को दनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य इहागतो वा ी रक्षोपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रदमागतं वा इत्येवमोचो बहवो विचिष्ट रक्षो गुणास्तत्र समेत्य सर्वे सप्राणिसङ्गां स गृहां स वृक्षां दग्धां पुरीं तां सहसा समीक्षि ततस्तु लङ्कास प्रदग्धा स राक्षसा शाश्वरतासनागा सपक्षिसङ्गासमृगासवृक्ष रुरोददीना तुमुलं सशब्दं हा तात हा पुत्रककान्तमित्र हा जीवितं भोगयुतं सुपुण्यम् प्रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दकृतो घोरतरस्सु भीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयो दा हनुमतक्रोधबलाभिभूता बभुवशापोपहते वलङ्का सम्भ्रमत्रस्तविषन्न राक्षसां समज्ज्वलज्ज्वालहुताशनाङ्कितां ददर्शलङ्कां हनुमान्मकामनाः स्वयं वा वनिं वङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां गृहरत्नमालिनीं तस्थौ हनूमान् पवनात्मज त्रिकोटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवांशु माली स राक्षसां स्तान् हत्वा वनं च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु च जगाम रामं मनसा महात्मा ततस्तुतं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्धेव गणाश्च सर्वे वङ्क्त्वा वनं महादेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्का रम्यां रराजसमः तत्र देवास गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं को सञ्चिन्त्य सर्वभूतानि तत्र सुहो देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधर भूतानि भूतानि णिमहन्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे लङ्गादाहो नाम चतुःपञ्चाशर्गः